हरि ओम् नमो नमः। नमो नमः। मया सार्धम् अस्माकं सौर्तयतीन्द्रः अपि अस्ति। सौर्तयतीन्द्रः ह्यः सायन्नसमये अस्माकं पर्णशालां प्रति आगतवान्। आगत्वा पुनः अद्य सायन्नसमये आवाम् अस्माकं दम्मर्तनयतीन्द्रस्य पर्णशालां प्रति आगतवान्। अस्माकं पर्णशालां पुराणपर्णशालाम् इति पूर्वे जनाः अद्यत्वे जनाः विहारं कुर्वन्ति। भवान् पूर्वे आगतवान् खलु अस्मिन् विहारं प्रति? अहं बहुकालतः आगतवान्, परन्तु आसनसमये नागतवान्। अस्तु। अद्य बहुकालतः अत्र आगतवान्। अस्तु। नायकतीन्द्रः दृष्टवान् खलु? आं निश्चयेन प्रप्रथमैव अस्माकं नायकातीन्द्रः दृष्टवान्। नमनम् अपि कृत्वा अस्माकं दम्मरत्नयतीन्द्रस्य प्रकोष्ठं प्रति गतवान्। अस्तु अस्तु। इदानीं वयम् अस्माकं दम्मरत्नयतीन्द्रस्य पर्णशालां द्रष्टुमपि आगतवान्। इदानीं विहारे अपि च बोधिद्रुमे बोधिद्रुमम् आसीत्। आसीत्। तत्र समीपे अस्मिन् समीपे वयं चर्चां कर्तुम् आगतवान्। भवतः कृते वक्तुं किमपि अस्ति खलु? किमपि नास्ति, परन्तु अत्र तत्र सर्वत्र पर्यावरणं कथम् इति द्रष्टुम् आवश्यकम्। अतः इतोपि चलच्चित्रं कुर्मः। निश्चयेन कुर्मः। अस्तु। धन्यवादः सर्वेषां धन्यवादः। कृते।